ॐ श्रीमात्रे नमः ॐ कल्याण्ये नमः ॐ त्रिपुराजे नमः ॐ बालाजय नमः ॐ माजाजय नमः ॐ त्रिपुरसुन्दर्ये नमः ॐ सुन्दर्ये नमः ॐ सौभाग्यवत्यै नमः ॐ क्लीङ्कार्ये नमः ॐ सर्वमङ्गलाये नमः ॐ हरिंकार्ये नमः ॐ स्कन्दजनन्ये नमः ॐ पराजय नमः ॐ पञ्चदशाक्षतये नमः ॐ त्रैलोक्ये नमः ॐ मोहिन्ये नमः ॐ सर्वेस्ये नमः ॐ सर्वरूपिण्ये नमः ॐ सर्वसंक्षोभिन्ये नमः ॐ पूर्णाय नमः ॐ नवमुद्रेश्वर्ये नमः ॐ शिवाय नमः ॐ ॐ नमः ॐ अनङ्गभुवनेश्वर्ये नमः ॐ ॐ नमः ॐ अमृतोद्भवे नमः ॐ मोहिन्ये नमः ॐ परमानन्दाय नमः ॐ कामेश्ये नमः ॐ तरुण्ये नमः ॐ कलायै नमः ॐ कलावत्ये नमः ॐ ॐ भगवत्ये नमः ॐ पद्मनागिन्ये नमः ॐ किरीटिन्ये नमः ॐ सौगन्धिन्ये नमः ॐ सरिद्वैन्ये नमः ॐ मन्त्रिण्ये नमः ॐ मन्त्ररूपिण्ये नमः ॐ तत्त्वत्रयायै नमः ॐ तत्त्वमयायै नमः ॐ सिद्धाये नमः ॐ त्रिपुरवासिन्ये नमः ॐ श्रीमत्ये नमः ॐ महादेव्ये नमः ॐ कालिन्ये नमः ॐ परदेवताये नमः ॐ कैवल्यरेखाये नमः ॐ वसिन्ये नमः ॐ सर्वेश्ये नमः ॐ सर्वमातृके नमः ॐ विष्णुरूपिण्ये नमः ॐ देवमात्रे नमः ॐ सर्वसम्पत्प्रदायिन्ये नमः ॐ आधाराय नमः ॐ हिते नमः ॐ हितपत्निक्ये नमः ॐ स्वाधिष्ठानचक्राये नमः ॐ समाजे नमः ॐ समाश्रजाय नमः ॐ ॐ नमः ॐ पद्मासनासीनाय नमः ॐ विशुद्धाय नमः ॐ स्थलयोगिन्ये नमः ॐ संस्थिताय नमः ॐ अष्टत्रिंशत्ये नमः ॐ कलामूर्त्ये नमः ॐ सुषुम्ने नमः ॐ चारुमुद्यामे नमः ॐ योगीश्वर्ये नमः ॐ मुनिमुख्यदायिन्ये नमः ॐ परब्रह्मणे नमः ॐ स्वस्वरूपिण्ये नमः ॐ चतुर्भुजे नमः ॐ चन्द्रचूडे नमः ॐ पुराणिने नमः ॐ आगमरूपिण्ये नमः ॐ कारिणे नमः ॐ प्रणविने नमः ॐ महाविद्ये नमः ॐ महाप्रणविने नमः ॐ प्रणवतन्त्ररूपिण्ये नमः ॐ भूतेश्वर्ये नमः ॐ भूतमये नमः ॐ पञ्चासद्वर्णरूपिण्ये नमः ॐ ष नमः ॐ महाभूत्ये नमः ॐ कामाक्ष्ये नमः ॐ दलमातृके नमः ॐ आधारशक्त्यै नमः ॐ तरुण्ये नमः ॐ लक्ष्म्ये नमः ॐ त्रिपुरभैरव्ये नमः ॐ त्रिकोणमध्यमे नमः ॐ त्रिदशायै नमः ॐ षट्कोणपुरवासिन्ये नमः ॐ नवकोणपुरवासिन्ये नमः ॐ बिन्दुस्थलसंस्थिते नमः ॐ अघोरमन्त्रतपभामिन्ये नमः ॐ अघोरमन्त्रितपदभामिने नमः ॐ भावरूपिणे नमः ॐ सङ्कर्षिण्ये नमः ॐ धात्र्ये नमः ॐ कात्यायिन्ये नमः ॐ शिवान्ये नमः ॐ सुलभे नमः ॐ दुर्लभे नमः ॐ शास्त्रे नमः ॐ महाशास्त्रे नमः ॐ शिखण्डिने नमः ॐ शिखरिणे नमः ॐ पदाराध्याय नमः ॐ श्रीपादिके नमः ॐ चक्रसञ्चारिणे नमः ॐ त्रिपुराम्बिकायै नमः ॐ बालालीलाविनोदिन्ये नमः ॐ महात्रिपुरे श्रीभवान्ये नमः ॐ शिवशक्त्यात्मिके नमः శ్రీ బాలాత్రిపురసుందరీదేవ్యై నమ